हरिः ओम्। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजाय। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः। नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः। राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कौशलेन्द्रस्य रामस्याक्लिष्टकर्मणः। हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं। बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। रामाय रामचन्द्राय रामभद्राय वेधसे। रघुनाथाय नाथाय सीतायाः पतये नमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातरया जुहाव। पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। शरणागत दीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते। सर्वाविनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। श्रीगुरुचरणकमलेभ्यो नमः। अद्य मम व्याख्याने समुपस्थिताः अस्माकं सर्वेपि हितचिन्तकाः, संस्कृतसंरक्षणतत्पराः, संस्कृतसमुपसेविनः विद्वांसः एवञ्च अस्य पटलस्य सञ्चालकाः अन्ये च सदस्याः एवञ्च प्रतिदिनं कारकप्रकरणस्य व्याख्यानं श्रोतुकामनया समागतवन्तः सर्वेपि विद्वांसः अहं भवतां पुरतः पुनः कारकप्रकरणं लघुशब्देन्दुशेखरस्थं कारकप्रकरणं पुनः अहम् आरभे। अद्य प्रथमा विभक्त्यर्थ प्रकरणं निरूप्य इदानीं शेखरोक्तदिशा कारकेति सूत्रस्य विवरणं व्याख्यानम् अस्माभिः यत्र क्रियते। महतः प्रमोदस्य अयं क्रमः, यतोहि कारकप्रकरणाध्ययनकाले एव यदा गुरुचरणाः मां पाठितवन्तः तस्मिन् काले एकं पुस्तकं मम पार्श्वे आसीत्, यस्मिन् पुस्तके किमपि लिखितं नासीत्। पठित्वा प्रकोष्ठे च समागत्य गुरुचरणैः किम् उक्तम् एतत् सर्वस्यापि गुरुचरणोक्तवाक्यस्य अनुवादः तस्यां पुस्तिकायां मया अध्ययनकाले एव कृतः अनुवादः। यच्च अनुभूतं स्वान्तः सुखाय तत्सर्वस्यापि अनुभवस्य वितरणम् अस्माभिः भवतां पुरतः क्रियते।
तत्र प्रथमा विभक्त्यर्थ करणम् इदानीं समाप्तम्। द्वितीया विभक्त्यर्थस्य निरूपणक्रमे या भूमिका नागेशभट्टेन निहिता तां भूमिकाम् आदौ अहम् उपस्थापयामि। नागेशभट्टेन कर्म संज्ञा विधायक सूत्रस्य निरूपणात् पूर्वं सूत्र व्याख्यान क्रमात् पूर्वं कारके इत्याकारकं सूत्रं व्याख्यातं नागेशेन। यद्यपि मनोरमादि ग्रंथेषु प्रथमा विभक्त्यर्थ निरूपणानन्तरमेव कर्मसंज्ञा विधायक सूत्रस्य व्याख्यानम् आगतम् आसीत्, किन्तु शेखरे एतादृशी स्थितिः नास्ति। शेखरे प्रातिपदिकार्थ सूत्र निरूपणानन्तरं संबोधने चेत्याकारकं सूत्रं निरूपितं। तदनन्तरं कर्मसंज्ञा विधायक सूत्रस्य व्याख्यानात् पूर्वं तत्र कारके इत्याकारकं सूत्रस्य इत्याकारकं सूत्रं नागेशभट्टेन निरूपितं। मनोरमादि ग्रंथेषु एष क्रमः नास्ति। मनोरमादि ग्रंथेषु प्रातिपदिकार्थ संबोधने च सूत्रद्वयस्य निरूपणानन्तरं कर्मसंज्ञा विधायकानि यानि सूत्राणि तेषां सर्वेषां सूत्राणां व्याख्यानं क्रमेण तावत् मनोरमायां विहितं। किन्तु अत्र कर्मसंज्ञा विधायक सूत्राणां यत्किमपि व्याख्यानम् अपेक्षितं तस्मात् पूर्वं तत्र कारके सूत्रं व्याख्यायते। तत्र किं प्रयोजनं, किमर्थं? यतोहि संज्ञा विधायकानि कर्मसंज्ञा वा करणसंज्ञा वा अपादानसंज्ञा वा यानि यानि संज्ञा विधायकानि कर्मादि संज्ञा विधायकानि यानि यानि सूत्राणि सन्ति तेषु सर्वेषु सूत्रेषु कारके इत्याकारकं सूत्रं गच्छति। कथमिति? इदं सूत्रम् अधिकार सूत्रं। तत्रापि अधिकार सूत्रं संज्ञाधिकारः, संज्ञायाः अधिकारः। कारके इति प्रथमार्थे सप्तमी इत्येकः पक्षः। कारके इत्यत्र या सप्तमी वर्तते सा प्रथमार्थे सप्तमी वर्तते इति एकः कल्पः। प्रथमं कल्पम् आश्रित्य आदौ व्याख्यानं क्रियते। भवन्तः इदानीं शृण्वन्तु। कारकस्य उपरि महती चर्चा अस्माभिः क्रियते। किन्नाम कारकम्? अत्र कारके इति या सप्तमी वर्तते सा सप्तमी नागेशभट्टेन व्याख्यायते। इयं सप्तमी प्रथमार्थे। तर्हि प्रथमार्थे सप्तमी क्वचित् श्रुता नवा श्रुता क्वचित् अस्ति भवति नवा भवति। किं वा प्रथमार्थे सप्तमी इति नूतनः अयं पक्षः आगच्छति वा आहोष्यत? प्रथमार्थे सप्तमी अन्यत्रापि क्वचित् दृश्यते वा इति सर्वं मनसि कृत्य नागेशभट्टः कथयति। प्रथमार्थे सप्तमी न केवलं कारके अन्यत्रापि बहुषु स्थलेषु अस्माभिः दृश्यते। यथा द्वन्द्वे चैत्याकारकं सूत्रं तत्र स्वयमेव तत्र ग्रन्थकारः कथयति द्वन्द्वे चैत्याकारकं सूत्रं। द्वन्द्वे या सप्तमी वर्तते सा प्रथमार्थे सप्तमी। द्वन्द्वे इत्यस्य अर्थः द्वन्द्वः, तथैव कारके इत्यस्य अर्थः कारकं। भवद्भिः अजन्त पुल्लिङ्ग प्रकरणे द्वन्द्वे चैति सर्वनाम संज्ञा निषेधकं सूत्रं द्वन्द्वे च तत्र प्रथमार्थे सप्तमी। द्वन्द्वे इत्यस्य अर्थः द्वन्द्वः। द्वन्द्वः सर्वनाम संज्ञको न भवति इति सूत्रार्थः इति एकः पक्षः। द्वन्द्वे घटकतया विद्यमानानि सर्वादीनि सर्वनामानि न भवन्ति इति अपरः पक्षः। तर्हि द्वन्द्वः यदि प्रथमार्थे सप्तमी तदा द्वन्द्वः सर्वनाम संज्ञको न भवति। समुदायस्य सर्वनाम संज्ञायाः निषेधः इत्येकः पक्षः। तर्हि द्वन्द्वे इत्यत्र यथा प्रथमार्थे सप्तमी द्वन्द्वः सर्वनाम संज्ञको न भवति, अतः द्वन्द्वस्य वर्णाश्रमे तर्हि इत्याकारकस्य समुदायस्य सर्वादिगणे पठितत्वाभावात् सर्वनाम संज्ञायाः अप्राप्तौ तत्र सर्वादीनि सर्वनामानि सूत्रे तदन्त विधि क्रियते। तदन्तस्यापि इयं संज्ञा इति ज्ञापनं क्रियते द्वन्द्वे चेति निषेध सामर्थ्यात्। यदि प्रथमार्थे सप्तमी न स्यात् तदा सर्वनाम संज्ञायाः अप्राप्तौ तदन्तस्यापि इयं संज्ञा इति कथनं सर्वथा असंगतं स्यात्। अतः प्रथमार्थे सप्तमी इति अयं पक्षः बहुषु स्थलेषु प्रसिद्धः। तदवत् कारके इत्यत्रापि प्रथमार्थे सप्तमी जस्य अर्थः कारकम्
तर्हि संज्ञायाः अधिकारः यथा प्रत्ययः इति अधिकारसूत्रं तत्र नागेशभट्टः वदति संज्ञाधिकारः तथैव कारके इति प्रथमार्थे सप्तमी कारकमित्यर्थः संज्ञाधिकारः अर्थात् कारकमिति संज्ञा एतस्याः संज्ञायाः तत्तद् संज्ञाविधायकेषु सूत्रेषु विनियोगः अधिकारोणां विनियोगः एतावता कर्तुरीप्सितमं कर्म इत्यादिषु सूत्रेषु कारकम इति गच्छति यदि कारकम गच्छति तदा तत्र अन्वयो भवति एकवाक्यतया तत्र कारकम गच्छति इति तत्र कारकम इति एका संज्ञा वर्तते कर्मिति अपरा संज्ञा उभयोः संज्ञयोः समावेशः कथं भविष्यति इति विचारः करिष्यते तत्र वाक्यभेदेन अस्माभिः संज्ञयोः समावेशः क्रियते कर्तुः ईप्सितमं कारकं स्यात् उक्तं च कारकं कर्म संज्ञकं स्यात् इति एतादृशः विनियोगः परस्परं निवेशः एतवाक्यभेदेन तत्र सर्वं विनियोगः कृतो वर्तते इति ध्रुवमपायपादानम् इत्यत्रापि विचारः आगतः तर्हि इदं निश्चितं जातं यत् कारकं कर्म संज्ञकं स्यात् कर्तुः क्रियया कारकं कर्म संज्ञकं स्यात् तो कर्तुः क्रियया इष्टतमं यत् कारकं तत्कर्म संज्ञकं स्यात् तर्हि कारकं कर्म संज्ञकं स्यात् यदि तदा किं नाम कारकम् इति विचारः आदौ कर्तव्यः अन्यथा कर्तुः क्रियया इष्टतमं यत् तत् कारक संज्ञं स्यात् उक्तं च कारकं कर्म संज्ञकं स्यात् अत्र कर्म संज्ञा विचार प्रसंगे कारकस्य कर्म संज्ञा भवति तर्हि आदौ विज्ञेयं कारकं किं यस्य कर्म संज्ञा अतः अतएव कर्म संज्ञा तत्तद संज्ञा विधायक सूत्र व्याख्यानात् पूर्वं भूमिका रूपेण तत्र कारकम इति विज्ञेयम् यदि कारकम इति न ज्ञायते तदा अग्रे कारकम उपजीव्य जाय विधीयमानं यद्यत् कार्यं तत्तत् कार्यस्य ज्ञानं न भविष्यति कर्म संज्ञायाः संज्ञिकः इति ज्ञानं न भविष्यति अपादान संज्ञायाः संज्ञिकः यदि कारकं तस्य अर्थः कः इति न भविष्यति अतः सर्वत्र दोषः सः दोषः न स्यात् तदर्थं कारके इत्यस्य विचारः क्रियते तर्हि पक्षद्वयं कारके इति प्रथमार्थे सप्तमीत्येकः पक्षः अमुं पक्षमाश्रित्य इदानीं विचारः क्रियते अमुं पक्षमाश्रित्यैव शेखरे विचारः आगतः संक्षेपेण पक्षद्वयस्य व्याख्यानम् अस्माभिः क्रियते तर्हि प्रथमा पक्षः प्रथमार्थे सप्तमी यस्यार्थः कारकमिति यदि कारकं तर्हि कारकमिति अन्वर्थः च इयं संज्ञा कथमिति महती इयं संज्ञा इति अनुरोधेन तो महती च इयं संज्ञा इत्यनुरोधेन अन्वर्थः च इयं संज्ञा तर्हि यदि अन्वर्थः महत्या संज्ञया अनुरोधेन इयं अन्वर्थः संज्ञा तर्हि अन्वर्थः कः कारकमिति अन्वर्थः च इयं संज्ञा तर्हि अन्वर्थः कः तर्हि अन्वर्थ विचार प्रसंगे आदौ नागेशभट्टः कथयति करोति इति कारकम् करोति इति कारकम् इति नागेशभट्टः आदौ कथयति करोति करोति इति कारकम् इयं व्युत्पत्तिः क्वागता तदा नागेशः स्वयमेव भाष्यं प्रमाणत्वेन उपन्यस्यति करोति क्रियां निर्वर्तयति इति भाष्ये व्युत्पत्ति दर्शनात् किमर्थं करोति क्रियां निर्वर्तयति निर्वर्तयति इत्यस्य विवरणं तावदागतं जनयति तर्हि क्रियां निर्वर्तयति क्रियां जनयति क्रियां अन्वयति भाष्ये तो केवलं करोति क्रियां निर्वर्तयति तर्हि एतादृशी व्युत्पत्तिः भाष्ये आगता स्वस्वशास्त्र संस्कार वासना वशात् सर्वस्यापि विदुषा संस्कार वासना भवति तत्तच्छास्त्र वासना वशात् व्युत्पत्तेः भिन्नः भिन्नः अर्थः सर्वैः क्रियते तर्हि करोति इति कारकं क्रियां निर्वर्तयति इति कारकम् एतद् व्युत्पत्तिवशादेव प्राचीनाः कथयन्ति क्रियां निर्वर्तयति इत्यस्य अर्थः क्रियां अन्वयति अतएव प्रौढ़मनोरमा ग्रंथस्य मूले एव प्राचीनैरुच्यते
क्रियाम अन्वयति करोति क्रियाम अन्वयति तेन क्रिया अनन्वयिनः कारक संज्ञा न भवति। अतएव ब्राह्मणस्य पुत्रं पंथानं प्रक्षति इत्यादौ ब्राह्मणस्य क्रिया अनन्वयित्वात् तस्य संज्ञा तत्र कारकत्व व्यवहारः न भवति इति प्राचीन मतमासीत्। प्राचीन मतस्य सर्वथा खंडनार्थम स्वकीयस्य मतस्य सर्वथा व्यवस्थापनार्थम नूतनां सरणिं गृह्णाति नागेशभट्टः। सः कथयति क्रिया अनन्वयिनो कारकः इत्यस्य अर्थः क्रिया अजनकस्य कारक संज्ञा न भवति। स्वमते ग्रंथम इदानीं व्यवस्थापयति। भाष्यस्य तात्पर्यं स्वकीये मते तावत् इदानीम् उपस्थापयति व्यवस्थापयति। नागेशः कथयति करोति क्रियां निर्वर्तयति इति भाष्यस्य तात्पर्यं क्रियाम् अन्वयति इत्यस्मिन् अर्थे नास्ति। क्रियाम् अन्वयति इत्यस्मिन् अर्थे नास्ति। कथं क्रियाम् अन्वयति इत्यस्मिन् अर्थे भाष्य तात्पर्यं नास्ति चेत् तदा कस्मिन् अर्थे भाष्य तात्पर्यं? तदा नागेशः कथयति क्रियां जनयति निर्वर्तयति इत्यस्य अर्थः क्रियां जनयति। यहाँ क्रियां जनयति यच्च क्रियां जनयति तत् कारकं भवति। अतएव कारकत्वं क्रियाजनकत्वम् इति प्रतिज्ञातम् आदौ एतस्य सूत्रस्य व्याख्यान प्रसंगे स्वयमेव नागेशभट्टः प्रतिजानाति कारकत्वं क्रियाजनकत्वं। कथं क्रियाजनकत्वं कारकत्वम् इति आगतं? कथं कारक शब्देन क्रियाजनकत्वं यत् तत् कारकमिति कथं कुतः आगतं? तदा कथयति भाष्ये करोति क्रियां निर्वर्तयति इति व्युत्पत्ति दर्शनात्। एतादृशी व्युत्पत्तिः भाष्ये आगता। तद् व्युत्पत्त्यनुरोधेन निर्वर्तयति इत्यस्य अर्थः संपादयति। संपादनं च क्रिया अन्वयद्वारापि भवितुमर्हति, जनकद्वारा जन्यजनक भावेनापि संपादनं भवितुमर्हति। अतः जनकत्वपक्षमाश्रित्य नागेशभट्टः विचारं करोति। निर्वर्तयति जनयति इत्यर्थः। तस्मात् क्रियां जनयति क्रियाजनकं जत् तत् का जनयति इति जनकं कस्य जनकम् इति करोति इत्यस्य अर्थः क्रियाजनकं। तर्हि क्रियाजनकं यत् तत् कारकम्। अस्य अर्थः क्रियानिष्ठ जन्यता निरूपित जनकतावत्वं कारकत्वं। जनकत्वपदेन कारणत्वं ग्राह्यं, जन्यपदेन कार्यत्वं ग्राह्यं। तरी क्रियानिष्ठ कार्यता निरूपिताया कारणता तच्च कारणतावत्वमेव कारकत्वं। कथं जनकत्वेन कारणत्वं ग्राह्यं जन्यत्वेन च कार्यं ग्राह्यं। तरी जनकत्वेन कारणं चेद ग्राह्यं तदा क्रियानिष्ठ जन्यता निरूपित जनकतावत् यत् तत् कारकं। क्रियानिष्ठ कार्यता तादृश कार्यता निरूपिता यस्मिन् पदार्थे कारणता तत्कारणतावत् यत् पदार्थ स्वरूपम तत्कारकम इति लक्षण से स्थिति। यदि जनकत्वेन कारणत्वं कारणं नांगीक्रियते तदा कथं नागेशः एवं ब्रूयात् यत् ब्राह्मणस्य पुत्रं पंथानं प्रक्षति इत्यादौ ब्राह्मणस्य न कारकत्वं कथं क्रियाजनकत्वाभावात् अन्यथा पुत्रेण अन्यथा सिद्धत्वात्। तरी ब्राह्मणे क्रियाजनक ब्राह्मण पदार्थः क्रियाजनकः नास्ति। प्रक्षिक्रियायाः जनकता पुत्रेण हि पुत्रद्वारैव सिद्ध्यति। प्रक्षिक्रियाजनकत्वं पुत्रे न ब्राह्मणे च अन्यथा सिद्धस्य सत्वात्। अतएव अन्यथा सिद्धि शून्यत्व विशिष्टं यस्य कस्यचित् कारकस्य कार्यस्य यत् कारणं तदेव कारणं भवति यद् अन्यथा सिद्धि शून्यत्व विशिष्टं भवति। ब्राह्मणः अन्यथा सिद्धा पुत्रेण। अतएव नागेशः कथयति ब्राह्मणस्य नकारकत्वं पुत्रेण अन्यथा सिद्धत्वाभावात् अन्यथा सिद्ध्या तत्त्वाभावात् क्रियाजनकत्वाभावात्। चतुर्थः अन्यथा सिद्धः। चतुर्थः अत्र अन्यथा सिद्धः यथा न्यायादि ग्रंथेषु कारण विचार प्रसंगे अन्यथा सिद्धि विषय उक्तम्। शिष्टैः जस्य जस्य पदार्थस्य अन्यथा सिद्धत्वेन व्यवहारः कृतः सः सः अन्यथा सिद्धः। अतः अन्यथा सिद्ध शून्यत्व विशिष्ट नियत पूर्ववर्तित्वं यस्य कस्यापि कार्यस्य नियत पूर्ववर्तित्वं
भवति अन्यथा सिद्ध शून्यत्व विशिष्टम तदेव कस्यचित् कार्यस्य किमपि जनकं भवति तदेव अत्र जनकत्वेन विवक्षितं वर्तते। एवञ्च चतुर्थ अन्यथा सिद्धस्य सत्त्वात् यथा कुलाल जनकः अन्यथा सिद्धः तथैव अत्र चतुर्थः अत्र अन्यथा सिद्धः ब्राह्मणः। अतः अन्यथा सिद्धि शून्यः नास्तिदं कारणं तस्मात् कारणं नास्ति। प्रक्षिक्रिया जनकता ब्राह्मणे नास्ति। पुत्रद्वारैव प्रक्षिक्रियायाः निष्पादन सत्वात्। एवञ्च तत्र कार्याव्यवहित प्रागप्रतित्वेन ब्राह्मणस्य सत्त्वेपि तस्य अन्यथा सिद्धत्वात् क्रियानिष्ठ जन्यता निरूपित जनकतावत्वं ब्राह्मणे नास्ति। अतः ब्राह्मणस्य क्रियाजनकत्वाभावेन तत् अन्यथा सिद्ध शून्यत्व विशिष्ट क्रियाजनकत्वाभावेन तत्र कारकत्वं न तिष्ठति, कारकत्वं न भवति। अतएव मूलग्रन्थे नागेशभट्टः कथयति अत्र ब्राह्मणस्य पुत्रं पन्थानं पृच्छति। अत्र ब्राह्मणस्य पुत्रं पन्थानं पृच्छति इत्यादौ ब्राह्मणस्य न कारकत्वं न क्रियाजनकत्वं कथं पुत्रेण अन्यथा सिद्ध्या तत्त्वाभावात्। अन्यथा सिद्ध्या तत्त्वाभावात् इत्यस्य अर्थः क्रियाजनकत्वाभावात्। यतः अयं ब्राह्मणः अन्यथा सिद्धः पुत्रेणैव क्रियानिष्ठ जन्यता निरूपित जनकता पुत्रेणैव निष्पादिता भवति, न तावद् ब्राह्मणस्य अत्र आवश्यकत्वम्। अतः आवश्यकत्व नियत पूर्ववर्तित्वेन आवश्यकत्वाभावात् अस्य ब्राह्मणस्य चतुर्थ अन्यथा सिद्धत्वस्य सत्त्वेन नायं तावद् नेदमस्य कारकत्व व्यवहारः। अतएव तत्र चतुर्थ अन्यथा सिद्ध्या कुलाल जनकस्य इव यथा कुलाल जनकः अन्यथा सिद्धः न तावद् घटं प्रति तावद् कारणं। कुलाल जनकः घटं प्रति कारणं न भवति। कथम अन्यथा सिद्धत्वात् तथैव प्रक्षिक्रियायाः कारणं ब्राह्मणः न भवति। अन्यथा सिद्धत्वात् पुत्रः एव प्रक्षिक्रिया निरूपित जन्यता निरूपित जनकतावत्वेन कारकत्वम्। अतः तत्र ब्राह्मणस्य पुत्रं पन्थानं पृच्छति। अत्र चतुर्थ अन्यथा सिद्ध्या कुलाल जनकस्य इव अत्र कारकत्वं कारणत्वस्य अभावात् न कारकत्वमिति नागेशस्य अभिप्रायः। भवद्भिः वह्नेऽहं ज्ञातं तत्र नागेशेन प्रतिज्ञातं। करोति इत्यस्य अर्थः क्रियां निर्वर्तयति, निर्वर्तयति इत्यस्य अर्थः जनयति। तस्मात् क्रियानिर्वर्तकत्वं क्रियाजनकत्वं कारकत्वम् इति सुतरां सिद्धं। तत्रापि जनकत्वं नाम कारणत्वं कारणं तदेव भवति इति अन्यथा सिद्ध शून्यं भवति। अतः अन्यथा सिद्ध शून्यत्व विशिष्ट क्रियानिष्ठ जन्यता निरूपित जनकतावत्वं कारकत्वं कारणत्वं वा इति कारकस्य लक्षणम् इदानीं निष्पन्नम् एकः पक्षः इति। अयं पक्षः एकः आसीत्। द्वितीयः पक्षः यद्यपि अत्र व्याख्यातं नास्ति किन्तु भवतां पुरतः सोऽपि पक्षः आगच्छेत् इति धियैव संक्षेपेण तं पक्षम् अहम् उपस्थापयामि। अपरः पक्षः भाष्यकारेण पक्षद्वयं कारकविषये पक्षद्वयम् उपस्थापितम्। एकः पक्षः प्रथमार्थे सप्तमी इति, एकः पक्षः कारकशब्दः क्रियापरः। तत्र प्रथमार्थे सप्तमी तस्मिन् पक्षे नास्ति। द्वितीय पक्षस्य व्याख्यानम् इदानीं क्रियते। कारके इत्यस्य अर्थः क्रियायाम्। यतो हि कारक शब्दः क्रियापरः। यदि क्रियापरः कारक शब्दः तदा करोति इति व्युत्पत्तिः एतस्मिन् पक्षे कथं संघटते? तर्हि करोति कर्तृकर्म व्यपदेशान् इति व्युत्पत्तिः। करोति इत्यस्य अर्थः कर्तृकर्म व्यपदेशान् करोति इति व्युत्पत्तिः। या कर्तृत्व कर्मत्व व्यवहारं करोति तदेव कारकम। कर्तृत्व कर्मत्व व्यपदेश हेतु व्यपदेश कारकम किम क्रिया एव। यदि क्रिया न स्यात् तदा अयं कर्ता इदं कर्म इदं करणम इदं संप्रदानत इति व्यवहारः न स्यात्। अतः
कर्तृकर्म व्यपदेश हेतुता क्रियायां वर्तते अतः करोति कर्तृकर्म व्यपदेशान इत्याकारक व्युत्पत्तेः सत्वात् कारके इत्यस्य अर्थः क्रियायां। अतएव भाष्यकारः यद्वा कारक शब्दः क्रियापरः, यदि कारक शब्दः क्रियापरः इति पक्षान्तरं यस्य अर्थः क्रियायां तर्हि सप्तम्यर्थः कः? तर्हि सप्तम्यर्थः निरूपितत्वम्। निरूपितत्वं वैषयिकीयं सप्तमी विषयता च निरूपितत्वेन अत्र निरूपितत्वं सप्तम्यर्थः जनकस्य अध्याहारः क्रियते। क्रियायाम् इत्यत्र या सप्तमी वर्तते सा सप्तमी वैषयिकी, तत्र वैषयिक्या सप्तम्याः अर्थः निरूपितत्वं, तस्मात् क्रिया निरूपितम् इत्यर्थः क्रिया कारके इत्यस्य अर्थः। कारके इत्यस्य अर्थः क्रियायां, क्रियायाम् इत्यस्य अर्थः क्रिया निरूपितम्। तर्हि क्रियायाः निरूपितत्वेन क्वान्वयः जनकस्य अध्याहारः क्रियते। तर्हि अध्याहृत जनकस्य एकदेशे जनकतायां निरूपितत्व संसर्गेण क्रियायाः अन्वयः आगतम्। तर्हि क्रियायाः निरूपितत्व संबंधेन अध्याहृत जनक पदार्थस्य एकदेशे जनकतायां निरूपितत्वेन अन्वयः। एतावता क्रिया निरूपिता या जनकता तद्वत् कारकम्। क्रिया निरूपिता जनकता, क्रियानिष्ठ जन्यता निरूपित जनकतावत्वं कारकत्वम् अस्मिन् पक्षेपि आगतम्। तर्हि करोति कर्म व्यपदेशान् इति व्युत्पत्त्या कारक शब्द क्रियापरः, क्रियायाम् इत्यस्य अर्थः क्रिया विषये विषयता च निरूपितत्व रूपा निरूपितत्व संसर्गेण तत्र जनक पदार्थैक देशे जनकतायाम् अन्वयः क्रिया पदार्थस्य, तस्मात् क्रिया निरूपित इत्यस्य अर्थः क्रियानिष्ठ जन्यता निरूपित जनकतावत्वं कारकत्वम् इत्यर्थः अस्मिन् पक्षे आगच्छति। तर्हि क्रियाजनकत्वं कारकत्वं पक्षद्वयेनापि आगच्छति। यदि प्रथमार्थे सप्तमी तत्रापि क्रियाजनकत्वं, यदि सप्तम्यर्थे सप्तमी क्वचित् ग्रंथेषु मन्येऽहं भवतां कदाचित् संदेहो भविष्यत्येव, यदि वैषयिकी सप्तमी विषयता च जनकत्व रूपा इत्यत्रापि क्वचित् ग्रंथेषु लिखितम्, किंतु गुरुचरणैः मध्यापितम् अत्र निरूपितत्वं सप्तम्यर्थः जनकपदस्य अध्याहारः। एवञ्च अध्याहृते जनकपदार्थैक देशे जनकतायां विभक्त्यर्थ निरूपितत्व संसर्गेण क्रिया इत्यस्य अन्वयः। एतावता क्रियानिष्ठ जन्यता निरूपित जनकतावत्वं कारकत्वम् इति कारक शब्दः क्रियापरः इत्यस्मिन् पक्षेपि तदेव लक्षणं भवति यल्लक्षणं कारकेति प्रथमार्थ सप्तमी पक्षे भवति। अतः अनयोः पक्षयोः न कश्चित् विरोधः। तर्हि प्रथमार्थे सप्तमी इति न स्वीकरणं भवति लाघवम्। तत्र सप्तम्याः विपर्यासः विपरिणामः न तावत् कर्तुं न कर्तव्यो भवति इति लाघवम्। तत्र सप्तम्यर्थे एव सप्तमी, अत्र सप्तमी तावत् प्रथमार्थे इति अतिरिक्तं कथनं कर्तव्यं भवति इति गौरवम् अत्र पक्षे केवलं गौरवस्य लाघवस्य चर्चा, अन्यथा उभयोः पक्षयोः एकमेव लक्षणम् आगच्छति क्रियाजनकत्वं कारकत्वम्। मन्येऽहं सर्वैः ज्ञातं क्रियाजनकत्वं कारकत्वमिति। अतएव शेखरकारः लिखति अतएव क्रियाजनकत्वं कारकत्वमिति लक्षणस्य अंगीकारादेव अस्य कारकस्य क्रियायाम् एव अन्वयः। अतएव एतस्य क्रियायाम् एव अन्वयः। एषां कारकाणां जनकानां सर्वेषां शरणां कारकाणां क्रियायामेव अन्वयः। कथं जनकस्य जन्याकांक्षा जन्यस्य च जनकाकांक्षा, जनकः जन्यम् आकांक्षते, जन्या च क्रिया जनकम् आकांक्षते। उभयोः जन्य जनकयोः पदार्थयोः तत्र परस्परम् आकांक्षायाः सत्वात् कारकस्य क्रियाजनकत्वस्य कारकस्य जन्यायां क्रियायामेव अन्वयः। तत्र जन्यस्य जनकाकांक्षा जनकस्य जन्याकांक्षा एतस्याः आकांक्षायाः सत्वात् कारकस्य अत्र क्रियायाम् एव अन्वयः।
कथम क्रियाजनकमिति ज्ञाते यदि कर्तुरीप्सितमं कर्म इति सूत्र विचार प्रसंगे यदि यत् क्रियाजनकं तत्तत् कर्मसंज्ञकं भवति तर्हि क्रियाजनकमिति ज्ञाते का चा सा क्रिया यां क्रियाम् इदं कर्म कारकं जनयति इति आकांक्षा भवति, जन्य आकांक्षा भवति। अतएव नागेशभट्टः कथयति क्रियाजनकमिति ज्ञाते का सा क्रिया यां क्रियाम् इदं जनयति। तर्हि कारकमिति कथने क्रियाजनकम्, क्रियाजनकं कारकमिति ज्ञाते का च सा क्रिया यां क्रियाम् इदं कारकं जनयति। एतादृश्याः जन्याकांक्षायाः जनकस्य सत्वेन जनकस्य कारकस्य आकांक्षावशात् जन्यायां क्रियायाम् अन्वेति इदं कारकम्। अतएव ग्रंथकारः कथयति क्रियाजनकमिति ज्ञाते काचा सा क्रिया इति आकांक्षोदयेन क्रियायाः जनकाकांक्षायाः जन्यायाः क्रियायाः जनकाकांक्षायाः जनकस्य कारकस्य जन्याकांक्षायाः सत्वेन तस्य जनकस्य जन्ये जन्यस्य च जनके अन्वयस्य औचित्यात्। अतएव तयोः तत्रैव अन्वयस्य औचित्यात् तत्रैव तस्य क्रियायामेव कारकस्य अन्वयस्य औचित्यात्। यतो हि कारकमिति ज्ञाते का च सा क्रिया यां क्रियामिदं जनयति इति आकांक्षोदयेन तत्र कारकस्य तत्रैव तस्यामेव क्रियायाम् अन्वयस्य औचित्यम्। अतएव क्रियायामेव कारकम् अन्वेति। उभयोः जन्याकांक्षयोर सत्वात्। अतः निश्चितं जातं कारकस्य अन्वयः क्रियायां नान्यत्र। यदि क्रियायाम् एतस्य अन्वयः न भवति तदा तत्कारकं नोच्यते। यतो हि कारकस्य अन्वयः क्रियायामेव जनकत्वेन जनकत्व भाव घटितत्वेन क्रियाकारक भाव संसर्गेण यस्य कस्यचित् पदार्थस्य अन्वय क्रियायां चेत् तदा कारकं जनकत्व घटित क्रियाकारक भाव संसर्गेण इति योज्यम्। गुरुचरणैः अध्यापितं जनकत्व घटित क्रियाकारक भाव संसर्गेण यस्य क्रियायाम् अन्वयः तत्कारकम्। अतएव मातुस्मरति इत्यादौ मातृपदार्थस्य क्रियायाम् अन्वयेपि तत्र क्रिया का जनकत्व घटित क्रियाकारक भाव संसर्गेण मातृपदार्थस्य स्मरण क्रियायां नान्वयः अपितु विषयत्व संसर्गेण विषयता संबंधेन मातृपदार्थस्य क्रियायाम् अन्वयः। अतः मातृ विषयकं स्मरणमिति अन्वय भवति न क्रियाकारक भाव संसर्गेण। यत्र जन्याजनकाकांक्षयोः क्रियाकारक भाव संसर्गः तत्संसर्गेण मातृपदार्थस्य स्मरति क्रियायां नान्वयः। अतएव मातु स्मरति इत्यादौ मातृपदार्थस्य कारकत्वं न भवति। अन्यथा शेषषष्ठ्यामपि कारकत्वं कदाचित् आगच्छेत्। अतएव उक्तं कारक प्रातिपदिकार्थ व्यतिरिक्तः अत्र शेषः सच शेषः संसर्गः। मातु स्मरति तत्र कः संसर्गः इति जिज्ञासायां विषयत्व संसर्गः विषय विषयी भाव संसर्गः विषय विषयी भाव संसर्गः क्रियाकारक भाव संसर्गः नास्ति। अतः क्रियाकारक भाव संसर्गेण यदि कदाचित् जनयोः पर अन्वयः जन्ये जनके वा भवति तदैव कारकत्व व्यवहारः। यदि अन्येन केनचित् संसर्गेण कस्यचित् पदार्थस्य अन्वयः कुत्रचित् क्रियायां भवति तदा कारकत्वेन व्यवहारो न भवति। अतएव मातुस्मृति इत्यादौ कर्मणः संबंध विवक्षायां षष्ठी समागते सति अत्र तावत् मातृपदार्थस्य क्रियाकारक भाव संसर्गेण स्मरण क्रियायां नान्वयः। अतएव मातुः इत्यस्य कारकत्व व्यवहारः न भवति। अतएव षष्ठी सिद्धा भवति। एवञ्च सिद्धं मातुस्मृति इत्यादौ इति आगतम्। इदानीं कारकस्य लक्षणस्य संपन्ने जाते सुसंपन्ने कारके लक्षणे सति तत्र सर्वेष्वपि कारकेषु समन्वयः कर्तव्यः। सर्वेष्वपि कारकेषु समन्वयः कर्तव्यः इति नागेशभट्टः इदानीं समन्वयं तावदीक्षति। कथं कारकलक्षणं समन्वितं भवति। लक्ष्ये
कारक लक्षणस्य लक्ष्यं कर्म, कारक लक्षणस्य लक्ष्यं करणं, कारक लक्षणस्य लक्ष्यं संप्रदानम् अपादानम् अधिकरणं, सर्वम् एतत् लक्ष्यम् एषु एषु लक्ष्येषु क्रियाजनकं गच्छति न वा इति विचारयितुम् इच्छति नागेशभट्टः। तत्रापि आदौ इदमपि भवद्भिः ध्यानं देयम्। क्रियाजनकं कारकम् इति ज्ञाते, क्रियाजनकं कारकम् इति ज्ञाते नटश्रुतम् इत्यादौ दोषः अस्ति। नटश्रुतं मन्येऽहं भवद्भिः श्रुतमेव। नटश्रुतम् इत्यत्र श्रवणक्रियायां नटस्य गीतिद्वारा अन्वयः। गीतिद्वारा, यदि गीतिद्वारा श्रुतम् इत्यत्र अन्वयः तर्हि न हि द्वारेण द्वारिणः अन्यथा सिद्धत्वं, कश्चित् पदार्थस्य तद्वारा कस्यचित् पदार्थे कस्मिंश्चित् पदार्थे अन्वयश्चेत् तदा तत्र अन्यथा सिद्धत्व व्यवहारो न भवति। अतः नटे कारकत्वम् अस्ति। गीतिद्वारा नट पदार्थस्य श्रवण क्रियायाम् अन्वयात् श्रवणस्य गीतिद्वारा जनकत्वात् नट पदार्थे तत् जनकत्व सत्वात्। अतः श्रवण क्रिया जनकत्वं गीतिद्वारा नटे, अतः नटस्य कारकत्वम् इदानीं प्राप्तं च कारकं कथं न भवद्भिः कल्पयितुं शक्यते अत्र अन्यथा सिद्धं। कथं न हि द्वारेण द्वारिणः अन्यथा सिद्धत्वमिति व्यवहारः। द्वारेण द्वारिणः अन्यथा सिद्धत्व व्यवहारो न भवति। अतः नटस्य अन्यथा सिद्धत्वं न सति। तस्मात् श्रवणक्रिया निरूपित जनकत्वं गीतद्वारा नटे। यदि नटे तत्र एतस्यापि कारकत्व व्यवहारः कर्तव्यः। कथं न कारकत्व व्यवहारः, अत्र कथं कारकं न भवति तदा वक्तव्यम्। अत्र कारक व्यवहारः अस्ति। अतएव आख्यातोपयोगे सूत्रे, आख्यातोपयोगे सूत्रे तत्र आख्यातोपयोगे उपयोगे किम एतस्य प्रत्युदाहरणं तावत् दीयते। नटस्य श्रवणं, नटस्य शृणोति, एतत् सर्वं तत्र दीयते। नटस्य श्रवणं, नटश्रुतम् इत्यादि वाक्यानि आगतानि भवन्ति। इदानीं तत्र नैव वक्ष्यामि, यतोहि ग्रन्थान्तरं भविष्यति। बहु आगतं कारके, किन्तु इदानीं वाक्यस्य व्याख्यानं, पङ्क्तिशः व्याख्यानं क्रियते, तत्र नैव वक्ष्यामः। नटश्रुतम् इत्यादौ कारकत्वमागतं। कारकादत्त श्रुतयोरासीत् सूत्रेण स्वरः प्राप्तः, अतः तत्र ग्रन्थकृता उक्तं कारक शब्दः स्वर्यते। स्वर्यते इत्यस्य अर्थः स्वर्यतेन अधिकारः। तर्हि कारक शब्देन अधिकारः अधिकं तावद् वक्तव्यं। तर्हि कारकेति अधिकारोक्त कारकम् उपजीव्य यदि संज्ञाम् उपजीव्य कारक व्यवहारः भवति चेत् तदा तत्र स्वरादिकं प्राप्तं भवति। अत्र नटश्रुतम् इत्यत्र क्रियाजनकत्वमस्ति, किन्तु कर्म, कर्ता, अधिकरण इत्यादि संज्ञाम् उपजीव्य कारकत्व व्यवहारः नास्ति। अतएव तत्र कारकादत्त श्रुतयोरासीत् सूत्रं न प्रवर्तते। एतत् सर्वं बहु विचारितं, किन्तु इदानीं ग्रन्थविस्तरभिया नास्माभिः आलोच्यते। भवन्तः इदानीं शृण्वन्तु। क्रियाजनकत्वं कारकमिति लक्षण समन्वयः कथं कर्तव्यः। अतः नागेशभट्टः कथयति सर्वेषां मूलग्रन्थे सर्वेषाम् इत्यस्य अन्वयः कारकाणां, सर्वेषां षण्णां कारकाणां कर्ता, कर्म, अधिकरण, संप्रदान, अपादान एवञ्च सर्वेषां षण्णां कारकाणां कुत्र कथं क्रियाजनकत्वं स्व अवान्तर क्रिया द्वारा सर्वाण्यपि कारकाणि अवान्तर क्रियां निष्पादयन् प्रधान क्रियां निष्पादयन्ति सर्वाण्यपि कारकाणि। अतः सर्वेषां कारकाणां कर्ता, कर्म, करण, अधिकरण, संप्रदान, अपादान एवं भूतानां षण्णां सर्वेषां कारकाणां स्व अवान्तर क्रिया द्वारा, अवान्तर क्रिया तत्र सर्वाण्यपि कारकाणि अवान्तर अमुख्यां क्रियां उत्पादयन्ति आदौ, तदनन्तरम् अमुख्य क्रिया निष्पादन द्वारा मुख्यां क्रियां प्रधानीभूतां क्रियां निष्पादयन्ति। तत्र प्राधान्यं नाम फलजनकत्वम्।
प्राधान्यन्नाम फलजनकत्वम, फलजनिका या क्रिया भवति सा क्रिया प्रधानीभूता भवति फलस्य जनकत्वात्। अतः फलजनिकाम व्याभावनाम व्यापारभूताम क्रियाम स्वस्व अवांतर क्रिया द्वारा सर्वेषां कारकाणां फलजनिकाम फलजनक प्रधान क्रिया निष्पादकत्वेन क्रियाकारकत्व व्यवहारः यथा अहम तावत् लक्षण समन्वयं करोमि। देवदत्तः काष्ठैः स्थाल्याम् ओदनं पचति। देवदत्तः काष्ठैः ओदनं स्थाल्यां पचति। अत्र बहूनि कारकाणि सन्ति। देवदत्तः इति एकं कारकं कर्तृकारकं। देवदत्तः कथं कर्तृकारकं पचति तत्र आख्यातार्थकर्त्रा सह एतस्य अन्वयः तस्मात् अभेदेन अन्वयः अभेदात् तत्र आख्यातार्थकर्तरि कर्तृत्वम् अभेदात् अत्रापि कर्तृत्व व्यवहारः आदौ उक्तम्। अतः देवदत्तः कर्ता कर्तृकारकं। काष्ठैः इति करणकारकं, स्थाल्यामिति अधिकरणकारकम्, ओदनमिति कर्मकारकं। तर्हि किम् एतानि यानि कारकाणि सन्ति तेषां सर्वेषां कारकाणां किं पाकक्रियाजनकत्वम् अस्ति न वा? सर्वाणि कारकाणि पाकक्रियां जनयन्ति न वा? यदि सर्वाण्यपि कारकाणि क्रियाजनकानि तदैव कारकाणि, यदि क्रियां नैव जनयन्ति तदा एतानि कारकाणि न सन्ति। अतः नागेशभट्टः कथयति सर्वाणि कारकाणि स्वस्वक्रियां निष्पादयन्ति। स्वस्वक्रिया निष्पादन द्वारा प्रधानीभूतां देवदत्तवृत्तिं फलजनिकां क्रियां निष्पादयन्ति। ध्यानं देयम्। यथा स्थाली किं निष्पादयति अवान्तर क्रियां स्वस्मिन् समावेशनं, स्वस्मिन् समावेशन रूपां क्रियां अवान्तर क्रियां संप्रति देवदत्त वृत्ति क्रिया प्रधानी भूता क्रिया अपितु स्थाली वृत्ति क्रिया च अप्रधानी भूता विकलित त्यजनकत्वात् देवदत्त वृत्ति क्रिया एव फलजनिका। अतः तत्र स्थालीया स्वस्मिन् समावेशन क्रियां निष्पादयन् इयं स्थाली देवदत्त वृत्ति क्रियां फलजनिकां क्रियां इयं स्थाली निष्पादयति। अतः स्वक्रिया निष्पादन द्वारा प्रधान क्रिया निष्पादकत्वेन क्रियाजनकत्वम् आगतम्। स्थाल्यां क्रियाजनकत्वम् आगतम्। अतः स्थाल्यामिति कारकम्। पुनः ध्यानं देयम्। स्थाली स्वस्मिन् समावेशनात्मिकां क्रियां निष्पादयन् तत्र देवदत्त वृत्तिं प्रधानीभूतां फलजनिकां क्रियां निष्पादयति अवान्तर क्रिया द्वारा। यदि स्थाली स्वस्मिन् समावेशनं न कुर्यात्, स्वात्मिकां क्रियां न कुर्यात्, तदा देवदत्त वृत्तिः काचिदपि क्रिया ओदने विकलित्यं नैवोत्पादयिष्यति, फलं नैवोत्पादयिष्यति। कथम ओदने विकलितिः न स्यात् यदि स्थाली स्वस्मिन् समावेशन रूपां क्रियां न कुर्यात्। अतः स्थाली स्वस्मिन् समावेशन रूपाया अवान्तर क्रिया तां क्रियां जनयन् प्रधानीभूतामपि क्रियां तावन् निष्पादयितुं साहाय्यं करोति। अतः स्वस्मिन् समावेशन रूप क्रिया निष्पादकत्वेन निष्पादनद्वारा प्रधान क्रिया निष्पादने साहाय्यकरणेन तत्रापि क्रियाजनकत्वेन कारकत्व व्यवहारः। अतएव ग्रंथकारः कथयति सर्वेषां कारकाणां स्व अवान्तर क्रिया द्वारा प्रधान क्रिया निष्पादकत्वमिति बोध्यम। प्रधान क्रिया निष्पादकत्वं सर्वेषां कारकाणां। कथम देवदत्तः एव प्रधान क्रियां निष्पादयति, किंतु नहीं देवदत्तः प्रधान क्रियां
यदि अवांतर क्रिया निष्पादनम न स्यात् तर्हि प्रधानीभूता क्रिया नागच्छेत। अतः स्व स्व अवांतर क्रिया निष्पादन द्वारा प्रधान क्रिया निष्पादनम सर्वेषां कारकाणाम, अतः प्रधान क्रिया निष्पादकत्वेन तत्र सर्वेषां कारकाणाम क्रियाजनकत्वेन कारकत्व व्यवहारः। एवंच यत् कारक वृत्ति व्यापारस्य यथा काष्ठ इत्याकारकम कारकम काष्ठैः इत्याकारकम कारकम कारकम किम तावत् क्रियां काम क्रियां निष्पादयति, कथम भूतां क्रियां निष्पादयति, तदा ज्वलन रूपां क्रियां उत्पादयति। ज्वलन रूपां क्रियां उत्पादयन् प्रधान क्रियां निष्पादयति। यदि काष्ठ न ज्वलेत, ज्वलन क्रियां काष्ठम न कुर्यात्, तदा देवदत्तः किं कुर्यात्। अतः काष्ठम ज्वलन रूप व्यापारम उत्पादयन् प्रधान क्रिया निष्पादकत्वेन कारकत्व व्यवहारः। एवंच सर्वेषु कारकेषु क्रिया निष्पादकत्वं तिष्ठति। स्वस्मिन् समावेशन रूप व्यापार निष्पादकत्वं तत्र स्थाल्यां, ज्वलन व्यापार निष्पादकत्वं काष्ठेषु, प्रधान विक्लित्य जनिकां प्रधान भूतां क्रिया निष्पादकत्वं देवदत्तादौ, एवंच सर्वत्र क्रिया निष्पादकत्वेन कारकत्व व्यवहारः। तर्हि इदानीम् आगतं यस्य कस्यापि व्यापारस्य यदि काष्ठवृत्ति व्यापारस्य प्राधान्येन विवक्षा क्रियते तदा तत्रापि कर्ता इति व्यवहारः। यथा काष्ठानि पचन्ति, यदि स्थाली वृत्ति व्यापारस्य स्वातंत्र्येण विवक्षा तदा स्वतंत्रः कर्ता, तत्रापि कर्तृत्व व्यवहारः स्थाली पचति। तर्हि यस्य कस्यापि कारकस्य यदा यदा स्वातंत्र्येण विवक्षा तदा तदा तत्र कर्तृत्व व्यवहारः। यदा स्वातंत्र्येण न विवक्षा, देवदत्त वृत्ति व्यापारस्य स्वातंत्र्येण विवक्षा, तदा अन्यत् कारकं, किंतु कारकम अस्तेव क्रिया निष्पादकत्वं सर्वेष्वपि भवति, केवलं तद्वृत्ति व्यापारस्य स्वातंत्र्येण विवक्षा नास्ति। अतएव सर्वेषां कारकाणां स्व स्व अवांतर क्रिया द्वारा प्रधान क्रिया जनकत्वेन कारकत्व व्यवहारः इति बोध्यम्। अत्रैव स्वीयं व्याख्यानं समापयामि। कारकस्य लक्षणम् अस्माभिः सम्पादितं। क्रियाजनकत्वं कारकत्वं, क्रियानिष्ठजन्यता निरूपितजनकतावत्वं, तत्रापि अन्यथा सिद्धशून्यत्व विशिष्टस्य सत्त्वेपि अन्यथा सिद्धशून्यत्व विशिष्ट क्रियानिष्ठजन्यता निरूपितजनकतावत्वं, एतत् सर्वं तावदस्माभिः निष्पादितं। ब्राह्मणस्य पुत्रं पन्थानं पृच्छति इत्यादौ ब्राह्मणस्य चतुर्थ अन्यथा सिद्धद्वारा न क्रियाजनकत्वेन कारकत्व व्यवहारः। एवंच कारकस्य क्वान्वयः जन्याकांक्षा क्रियां प्रति भवति, अतः तस्य क्रियायामेव अन्वयः इति सर्वम् अस्माभिः निष्पादितं। सर्वेषां कारकाणां स्वस्वावांतर क्रिया निष्पादन द्वारा प्रधान क्रिया निष्पादकत्वेन कारकत्व व्यवहारः इति लक्षण समन्वयः। देवदत्तः काष्ठे स्थाल्यां ओदनं पचति इत्यादिषु वाक्येषु अस्माभिः सम्पादितं। पुनः अग्रे विचारम् अहं करिष्यामि। कारक विषये अत्रैव स्वीयं व्याख्यानम् अहं समापयामि। एवं सर्वान् नमस्करोमि। धन्यवादाः, नमस्काराः।